श्रीकृष्ण द्वादश नामस्तोत्रम्। श्रीकृष्ण उवाच किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते। प्रथमे तु हरिं विद्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत्। पंचमं वेदगर्भं च षष्ठं च मधुसूदनं सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं हि जनार्दनम् कृष्णमेकादशं विद्यात् द्वादशं श्रीधरं तथा द्वादशैतानि नामानि विष्णुप्रोक्तान्यनेकशः सायं प्रातः पठेन्नित्यं तस्य पुण्यफलं शृणु। चान्द्रायणः सहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः। अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातःकाले पठेन्नित्यं सर्वपापैः प्रमुच्यते।